योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम् अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः प्रातस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः भगवन्तः पुराणपुरुषोत्तमाः अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः रसिकाः भावुकाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारम् अस्माभिः फाल्गुनमासे कृष्णपक्षे पापमोचिनी एकादश्याम् अर्थात् पापमोचिन्याम् एकादश्यां बुधवासरे एतदनुसारं मार्च मासस्य 26तमे दिनाङ्के 25 वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं वयं मिलित्वा विवेकचूडामणिरतिग्रन्थस्य श्रवणं चिन्तनं च कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। ध्यानसाधना प्रकरणे भगवत्पादाः आत्मतत्त्वस्य ब्रह्मतत्त्वस्यैव चिन्तनं कर्तव्यम्। एवं च तत्त्वमसीति महावाक्यं तुभ्यमेवास्ति तवैवास्ति तत्सिद्धं कुर्वन्ति तत्प्रतिपादयन्ति। ब्रह्मतत्त्वमसि भावयात्मनि अनया ध्रुवपङ्क्त्या भगवत्पादाः समुपदिशन्ति। महापुरुषाणाम् उपदेशः ज्ञानेन पूर्णः भवति धर्मेण पूर्णः भवति। कारणम् उपदेशशब्दः द्वयोः स्थानयोः एव भवति। ज्ञानोपदेशः भवति वा धर्मोपदेशः भवति। ज्ञानिनः वदन्ति ज्ञानोपदेशः, धर्माचार्याः वदन्ति धर्मोपदेशः। शास्त्राणि कथयन्ति उपदेशशब्दः तृतीयस्थाने न भवति। वा ज्ञानेन सह उपदेशशब्दः भवति वा धर्मेण सह उपदेशः भवति। वा यः कोऽपि मनुष्य उपदेशं ददाति तस्मात् उपदेशात् ज्ञानं निस्सरति वा धर्मः निस्सरति। भगवत्पादाः आचार्यचरणाः जगद्गुरवः सन्ति। आदिशङ्कराचार्याः यदा वदन्ति साक्षात् ज्ञानस्य मूर्तयः शम्भोर्मूर्तिश्चरति भुवने शङ्कराचार्यरूपा। तादृशी भगवतः शङ्करस्य मूर्तिः
एतस्मिन् भुवने विचरति शङ्कराचार्यरूपा इयं मूर्तिः वर्तते। तां मूर्तिं प्रणिपत्य पुनरेकवारं भगवत्पादाः ब्रह्मतत्त्वमसि भावयात्मनि अनया ध्रुवपङ्क्त्या किं कथयन्ति तत् शृण्मः। अग्रिमः श्लोकः वर्तते षड्भिरुर्मिभिरयोगी योगिरुद् भावितं न करणैर्विभावितं बुद्ध्यवेद्यमनवद्यमस्ति यद् ब्रह्मतत्त्वमसि भावयात्मनि। रथोद्धता इति वृत्तं वर्तते, अर्थात् एतस्मिन् श्लोके रथोद्धता छन्दोऽस्ति। तर्हि आदौ एतस्य श्लोकस्य पदच्छेदः षड्भिः ऊर्मिभिः अयोगी योगिरुत् भावितं न करणैः विभावितं बुद्धि अवेद्यम अनवद्यम अस्ति यत् ब्रह्म तत् त्वम् असि भावय आत्मनि इति पदच्छेदः। तर्हि अयमपि एकः बहु महत्वपूर्णः श्लोकः अस्ति। महापुरुषाः वदन्ति, जगद्गुरवः वदन्ति, सर्वाण्यपि वचनानि महत्वपूर्णानि एव भवन्ति। तथापि अस्माकम् एका जिज्ञासा भवति, अग्रिमे श्लोके भगवत्पादैः किं निरूपितं स्यात्, अग्रिमः श्लोकः किं वदति, किं कथयति, तादृशी एका जिज्ञासा भवति, कुतूहलत्वं भवति। यस्य श्लोकस्य चिन्तनं श्रवणं क्रियते अस्माभिः विचार्यते यद् अयं श्लोकः बहु महत्वपूर्णः अस्ति। तर्हि अत्र दुःखस्य षड् ऊर्मयः सन्ति, तरङ्गाः दुःखस्य। संसारः एकः सागरः। तर्हि संसारसागरस्य ऊर्मयः के सन्ति वा ऊर्मयः काः सन्ति, काः ऊर्मयः? तर्हि षड् ऊर्मयः। तेषां वचनानां तासाम् ऊर्मीणाम् अत्र निरूपणं वर्तते। एवञ्च एतासाम् ऊर्मीणां यः बोधः अस्ति, यत् तात्पर्यमस्ति, तद् बुद्ध्या कदाचित् अवगन्तुं शक्यते। ब्रह्मतत्त्वं बुद्ध्या अवगन्तुं न शक्यते। संसारः बुद्धिगम्यः अस्ति, आत्मतत्त्वं बुद्धिगम्यं नास्ति। अर्थात् बुद्ध्या आत्मनः परिचयः न भवति, संसारस्य परिचयः भवति। संसारस्य ज्ञानं स्वीकर्तव्यमस्ति, संसारः कीदृशः इति ज्ञेयमस्ति चेत् तत्र बुद्धिः सहायकी भवति। किन्तु ब्रह्मतत्त्वं कीदृशम्, आत्मतत्त्वं कीदृशं तद् ज्ञातुं बुद्धिः नावश्यकी। अत्र तत् स्पष्टं कृतं वर्तते। ब्रह्मतत्त्वस्यैव चिन्तनं कर्तव्यम् इति अस्माकं लक्ष्यम्। अतः अन्तिमा पङ्क्तिः सर्वत्र समाना अस्ति। तर्हि अत्र षड् ऊर्मयः सन्ति, षड् शत्रवः सन्ति। ऊर्मयः कुत्र भवन्ति, तरङ्गाः कुत्र भवन्ति? तर्हि संसारे सागरस्य कल्पना कृता वर्तते। संसारः कीदृशः? तर्हि सागरः। एवञ्च अटवी, अरण्यं, वनमपि अस्ति इति कृत्वा श्रीमद्भागवत महापुराणे पञ्चमस्कन्धे कदाचित् 13 अध्यायः अस्ति भवाटवी वर्णनं। तर्हि भवाटवी इत्यत्र भव नाम संसारः, अटवी नाम अरण्यं, वनं,
गहनं विपिनं वनं। संसारः सागरः अस्ति, संसारः वनमस्ति। उपमा प्रदत्ता वर्तते संसाराय, किन्तु अत्र भवसागरः इति प्रसिद्धः शब्दः वर्तते। भव नाम संसारः। भवशब्दस्य त्रयः अर्थाः भवन्ति। भव नाम भूधातु लोट्लकार मध्यम पुरुष एकवचनं भव अर्थात विद्यावान भव इत्यत्र विसर्गः नास्ति अन्ते, भव एतावदेव अस्ति। यदा भवः इति उच्यते चेत् भवः नाम भगवान् शङ्करः भवः, एवं च भवः नाम संसारः। तर्हि भवसागरः अर्थात् संसारसागरः। एतस्मिन् संसारसागरे षड् ऊर्मयः सन्ति, षड् शत्रवः सन्ति। षड् शत्रवः के सन्ति? तर्हि अस्माकं मनसि आगच्छति कामः, क्रोधः, लोभः, मोहः, मदः, मात्सर्यं वा मदं मात्सर्यम् इति षड् शत्रवः। किन्तु अत्र संसारसागरे ये तरंगाः सन्ति, याः ऊर्मयः सन्ति, ताः त्रिविधा वर्तते। प्राणस्य द्वे ऊर्मी भवतः, मनसः द्वे ऊर्मी भवतः, शरीरस्य द्वे ऊर्मी भवतः। एवं प्रकारेण आहत्य षडूर्मयः सन्ति। तर्हि प्रश्नः भवति, ताः ऊर्मयः काः? अत्र केवलं भगवत्पादे एतावदेव उक्तं षड्भिरूर्मिभिर्योगी योगिरुत्। तर्हि अत्र षड्भिः ऊर्मिभिः ताः ऊर्मयः काः इति भगवत्पादैः श्लोके न निरूपिताः, किन्तु प्रसिद्धः अयं विषयः अस्ति इति कृत्वा एतावदेव उक्तम्। यदा अस्माभिः सप्तर्षयः इति उच्यते चेत् के सप्तर्षयः? प्रसिद्ध अयं विषयः, ज्ञेयः अयं विषयः, सर्वेपि जानन्ति इति कृत्वा तत्र स्पष्टतायाः आवश्यकता न भवति। तद्वदयं सामान्यविषयः अस्ति, भारतीयाः सर्वेपि जानन्ति इति कृत्वा स्पष्टता न प्रदत्ता। किन्तु अस्माकं मनसि तु संशयः भवति, प्रश्नः भवति, एताः षडूर्मयः काः सन्ति? तत्रापि उक्तम् अस्माभिः प्राणानां वा प्राणस्य द्वे ऊर्मयः, मनसः द्वे ऊर्मयः, शरीरस्य द्वे ऊर्मयः। तर्हि सावधानेन श्रोतव्यम्। क्षुधतृषौ प्राणस्य प्राणानां वा द्वे ऊर्मी भवतः, एवं च बुभुक्षा अस्ति, एवं च पिपासा अस्ति इति द्वौ प्राणधर्मौ अस्माकं शरीरे 10 प्राणाः सन्ति, 5 प्राणाः, 5 उपप्राणाः। एतेषां सर्वेषामपि संयोगः एकेन शब्देन कर्तव्यः चेत् प्राणः वा प्राणाः। प्राणः शब्दः अकारान्त पुल्लिंग रामवत् अपि भवति, एवं च प्राणशब्दः नित्यबहुवचनान्तः अपि अस्ति। प्राणाः प्राणान् प्राणैः प्राणेभ्यः प्राणेभ्यः प्राणानां प्राणेषु हे प्राणाः। एवं प्रकारेण बहुवचने अपि सर्वाण्यपि रूपाणि भवन्ति। एवं च प्राणः प्राणौ प्राणाः, प्राणं प्राणौ प्राणान्, एवं प्रकारेण अपि रूपाणि भवन्ति। किन्तु यदा त्रिषु वचनेषु रूपाणि भवन्ति रामवत्, तस्मिन् समये अस्माकं शरीरे ये 10 प्राणाः सन्ति, तेषु 10 प्राणेषु यः प्रथमः अस्ति तस्यैव चर्चा चलति इति तात्पर्यं। किन्तु यदा नित्यबहुवचनान्तरूपेण अयं शब्दः चलति चेत् 10 प्राणानां समवायः, समूहः, संयोगः, एकत्वमस्ति इति अत्र तात्पर्यं वर्तते। तर्हि प्राणः, अपानः, व्यानः, उदानः, समानः
नागः, कूर्मः, कृकलकः, देवदत्तः, धनञ्जयः इति 10 प्राणाः। तत्र यदा अस्माकं मुखं पिपासायाः अनुभवं करोति, अर्थात जिह्वा अतृप्ता भवति एवं च जलमिच्छति, तर्हि अयं स्वभावः वर्तते, इयम् ऊर्मिः अस्ति प्राणतत्त्वस्य। यदा वयं भोजनविषये बुभुक्षाम् अनुभवामः, अर्थात भोक्तुम् इच्छा भवति चेत् अयमपि धर्मः, इयमपि ऊर्मिः, अयमपि तरङ्गः प्राणतत्त्वस्य वर्तते। अर्थात क्षुधा एवं च पिपासा वा क्षुध पिपासे, एतौ द्वौ धर्मौ द्वे ऊर्मयः प्राणतत्त्वस्य। षड् ऊर्मीणाम् अस्माभिः अत्र चर्चा क्रियते। तत्र पुनः द्वे ऊर्मी मनसः भवतः। तत्र एका ऊर्मिः अस्ति शोकः, एका ऊर्मिः अस्ति मोहः। एतौ द्वौ धर्मौ मनसः। मनः एव सदा सर्वदा शोकम् अनुभवति, मोहम् अनुभवति। यत्र शोकः यत्र मोहः तत्र मनः, एतत् स्मर्तव्यम्। यदि कश्चित् पृच्छति मनसः का व्याख्या, मनः अर्थात् किं, तर्हि द्वे उत्तरे भवतः। संशयात्मकं मनः इति प्रसिद्धं वाक्यं। मनसः प्रसिद्धा परिभाषा संशयात्मकं मनः। संशयः क्रियते, संशयं करोति, तद् मनः। मन शब्द नपुंसकलिंगे वर्तते। मनस् शब्दः अस्ति। मनः मनसि मनांसि, पयः पयसि पयांसि, वचः वचसि वचांसि, यशः यशसि यशांसि, प्रेयः प्रेयसि प्रेयांसि, श्रेयः श्रेयसि श्रेयांसि, एवं प्रकारेण रूपाणि भवन्ति। तर्हि मनः अर्थात् संशयात्मकं मनः। मनसः द्वितीया परिभाषा अस्ति शोकस्य मोहस्य वा शोकमोहयोः यत्र अनुभवः भवति तत् स्थानं नाम मनः। शोकः एवं च मोहः इति द्वे ऊर्मी मनसि भवतः वा मनसः अयं स्वभावः, एतदपि वक्तुं शक्यते। अर्थात यन्मनः शोकं करोति, यन्मनः मोहं करोति। एवं च शरीरस्यापि द्वे ऊर्मयः। द्वे ऊर्मी अर्थात तर्हि एका ऊर्मिः अस्ति जरा, द्वितीया ऊर्मी अस्ति मृत्युः। द्वे ऊर्मयः इति न, अपितु द्वे ऊर्मी भवतः शरीरस्य। शरीरं जराग्रस्तं भवति, शरीरस्य मृत्युः भवति। आहत्य षडूर्मयः भवसागरस्य संसारसागरस्य षड्भिरूर्मिभिर्योगी योगिरुत् इत्यत्र अस्माभिः प्रथमस्य शब्दस्यैव अत्र चर्चा विधीयते। तर्हि षड् क्लेशाः सन्ति, तत्र द्वौ क्लेशौ प्राणस्य, द्वौ क्लेशौ मनसः, द्वौ क्लेशौ शरीरस्य। आहत्य षडूर्मयः। संसारसागरे भवसागरे वयं निवसामः, अत्र षडूर्मयः भवन्ति। प्रतिदिनम् अस्माकं शरीरं क्षीणं भवति, प्रतिदिनं क्षीणं भवति शरीरम् इति तु प्रायः वक्तव्यं न भवति, कारणं शरीरशब्दस्य अर्थः एव भवति शीर्यते इति शरीरं। यत् क्षीणं भवति तत् शरीरं, यद् वर्धते वपुः, शीर्यते शरीरं।
शीर्यते नाम क्षीयते, क्षीणं भवति, प्रतिदिनं क्षीणं भवति। राजर्षि भर्तृहरिः स्मरणे आगच्छति। सः वदति वैराग्यमेवा भयम् इत्यस्मिन् विषये वदति रूपे जराया भयम्। बाल्यावस्थायां युवावस्थायां दर्पणं दृष्ट्वा अस्माभिः विचार्यते ओहो अहं तु रूपसम्पन्नः अस्मि। वा काचित् युवती भवति चेत् सा विचारयति, आत्मानं तत्र दृष्ट्वा दर्पणे दृष्ट्वा विचारयति ओ मादृशं रूपं तु अन्यस्य भवितुं नार्हति, अहं तु रूपसम्पन्नः वा रूपसम्पन्ना अस्मि, कोऽन्योऽस्ति सदृशो मया, एतादृशः भावः। किन्तु यत्र अस्माभिः अवलोक्यते तस्य संज्ञा अस्ति दर्पणः। तर्हि सः कथयति दर्पणः इत्यस्य शब्दस्य कः अर्थः? दर्पः न इति दर्पणः, दर्पः न कर्तव्यः। इदानीं रूपं दृष्ट्वा यः दर्पः क्रियते, गर्वः क्रियते, यत् मादृशं रूपं कस्यापि नास्ति, अहं त्रिभुवनसुन्दरः अस्मि वा त्रिभुवनसुन्दरी अस्मि, एतद् रूपं चिरन्तनं नास्ति, दीर्घकालं यावत् न स्थास्यति। कारणं रूपे जरायाः भयम्। यदि रूपमस्ति चेत् जरायाः भयं वर्तते, अर्थात् वृद्धावस्थायां रूपं न तिष्ठति। एवं च मृत्युः इयमपि नाम इयम् ऊर्मिः अपि शरीरस्य धर्मः। शरीरस्य ऊर्मिः अस्ति मृत्युः, शरीरस्य ऊर्मिः अस्ति जरा। तर्हि द्वे द्वे ऊर्मी अत्र निरूपिते। एवं प्रकारेण उक्तं षड्भिरूर्मिभिरयोगी योगिरुत्। अयं विषयः महत्वपूर्णः। अर्थात् प्राणानामपि चिन्तनं न कर्तव्यं, मनसः चिन्तनं न कर्तव्यं, शरीरस्य चिन्तनं न कर्तव्यं। देहाध्यासः, इन्द्रियाध्यासः, अंतःकरणाध्यासः, प्राणाध्यासः, अंतःकरणाध्यासः, एवं च स्वरूपविस्मृतिः। अज्ञानस्य एका अवस्था दर्शिता वर्तते। देहाध्यासः अर्थात् मम देहः एव आत्मा अस्ति, एतस्य देहस्यैव लालनं पालनं पोषणं कर्तव्यम् इति भावः। आत्मवत् देहरक्षणं देहाध्यासः। आत्मनः यथा रक्षणं कर्तव्यं भवति तथा रक्षणं यदि कश्चित् शरीरस्य करोति, देहाध्यासः। मिथ्याज्ञानं, दैहिकं ज्ञानं मिथ्याज्ञानं। देहविषयकं ज्ञानं महत्वपूर्णं नास्ति, अंतःकरणविषयकं ज्ञानं महत्वपूर्णं नास्ति, प्राणविषयकं ज्ञानं आवश्यकं नास्ति, इन्द्रियाणां वा इन्द्रियविषयकं ज्ञानमपि महत्वपूर्णं नास्ति। स्वरूपविस्मृतिः भवति। तर्हि शास्त्रस्य तु एकः सिद्धान्तः वर्तते, स्वस्वरूपानुसन्धानम्। अस्माकं मुख्यं दायित्वं किं, मुख्यं कर्म किं, मुख्या जिज्ञासा का, स्वस्वरूपानुसन्धानं। कोऽहम् इत्यस्य प्रश्नस्य उत्तरम् अन्विष्य ब्रह्मतत्त्वस्य चिन्तनम् एव अस्माकं सर्वेषामपि परमं चरमं लक्ष्यं वर्तते। तर्हि अत्र भगवत्पादाः कथयन्ति बुद्ध्या अपि अयं विषयः ग्रहीतुं न शक्यते, किन्तु षट्प्रकारकाः क्लेशाः सन्ति। षट्प्रकारकेषु क्लेशेषु किं किम् उक्तं? तर्हि क्षुत्, तृषा, शोकः, मोहः, वृद्धावस्था एवं च मृत्युः। एतेषु षट्सु अद्यावधि कोऽपि विजयं न प्राप्तवान्। एकोऽपि जनः तादृशः नास्ति। श्रीमद्भागवत महापुराणस्य अध्ययनं क्रियते चेत् सम्यक् प्रकारेण ज्ञातुं शक्यते।
प्राणे वा प्राणेषु विजयः प्राप्तः राज्ञा परीक्षिता। कारणम् अनशनव्रतं गृहीत्वा सः गङ्गातटे उपविष्टः। प्रायोपवेशव्रतं तेन कृतं। प्रायोपवेशव्रतम् अनशनव्रतम् एवं प्रकारेण तद्व्रतम् अत्र निरूपितं वर्तते। मध्ये मध्ये श्री सुखदेव मुनिः कथयति, हे परीक्षित्, यदि तृषा अस्ति चेत् जलं पिब, यदि क्षुधा अस्ति चेत् भोजनं कुरु। किन्तु राजा परीक्षित् जानाति, किं जानाति? भवतां ज्ञानं श्रुत्वा श्रुत्वा श्रुतस्य ज्ञानस्य अनुभवं कृत्वा कृत्वा मम प्राणस्य यौ द्वौ धर्मौ भवतः तौ द्वौ धर्मौ मया विस्मृतौ, अर्थात् जलमपि नेच्छामि अन्नमपि नेच्छामि। तत्र विजयः प्राप्तः। मनसः यौ द्वौ धर्मौ ये द्वे उर्मी भवतः, तत्रापि राजा परीक्षित् विजयं प्राप्तवान्, अर्थात् सः कथयति, इदानीं नास्ति शोकः नास्ति मोहः। किन्तु शरीरस्य यौ द्वौ धर्मौ भवतः तत्र वृद्धावस्था आगच्छति। तत्रापि कदाचित् वृद्धावस्था नागच्छति, युवावस्थायामेव कश्चित् शरीरं त्यजति चेत् वृद्धावस्थापि नागच्छति, अर्थात् जरापि नास्ति। श्रीमद्भागवत महापुराणे चतुर्थस्कन्धे पुरञ्जनोपाख्याने जरायाः बहु विस्तृतं वर्णनं वर्तते। का इयं जरा, तस्य वर्णनमस्ति पुरञ्जनपञ्चाध्याय्यां। तर्हि कदाचित् कश्चित् युवावस्थायां प्रौढावस्थायां शरीरं त्यजति चेत् तत्र जरा न भवति, वृद्धावस्था न भवति। किन्तु मृत्युः शाश्वतः धर्मः। एतस्य शरीरस्य मरणं मृत्युः निश्चितं निश्चितः, जातस्य हि ध्रुवोर्मृत्युः। श्रीमद्भागवत महापुराणे दशमस्कन्धे पूर्वार्धे प्रथमे वा द्वितीये अध्याये, प्रथमे अध्याये प्रायः एकः श्लोकः अस्ति। वसुदेवः कंसमुद्दिश्य कथयति, मृत्युर्जन्मवतां वीर देहेन सह जायते अद्य वाब्दशतान्तेर्वा मृत्युर्वै प्राणिनां ध्रुवः। अर्थात् सर्वेषामपि प्राणिनां मृत्युः ध्रुवः। ध्रुवः नाम निश्चितः अस्ति। मृत्यु शब्द पुल्लिंगे अस्ति, जन्म शब्द नपुंसकलिंगे अस्ति। गुर्जर भाषायां विपरीतम् अस्ति। जन्म शब्द पुल्लिंगे उच्यते, मृत्यु शब्द नपुंसकलिंगे उच्यते गुर्जर भाषायां। किन्तु संस्कृत भाषायां जन्मन् शब्द अस्ति। जन्म जन्मनि जन्मानि एवं प्रकारेण रूपाणि भवन्ति। एवं च मृत्यु शब्द यथा गुरु शब्द, भानु शब्द, वायु शब्द अस्ति, तद्वत् मृत्युः मृत्यु मृत्यवः, भानुः भानु भानवः। अस्तु, तर्हि कदाचित् अस्माभिः तृषा अपि जिता, बुभुक्षा अपि जिता, शोकः जितः, मोहः जितः, जरावस्था जिता, किन्तु अद्यावधि मृत्युः केनापि न जितं, मृत्युः न जितः। अर्थात् मृत्यौ कस्यापि विजयः नास्ति, एकस्यैव वर्तते। मृत्यौ कस्य विजयः? भगवतः शङ्करस्य। अतः सः मृत्युञ्जयः। मृत्यौ जयः इति मृत्युञ्जयः। विचारयन्तु, देवैः अमृतं पीतं तथापि मृत्युः न जितः। भगवता शङ्करेण विषं पीतं तथापि मृत्युः जितः, कारणं सः मृत्युञ्जयः। अत्र बहु आश्चर्यं भवति। मम मनसि यदा अयं विचारः आगच्छति, अहं तु गहनचिन्तने आपतामि। यद् देवैः अमृतपानं कृतं तथापि तेषां कालः निर्धारितः वर्तते, कालविजयिनः ते न सन्ति।
एवं च भगवता शङ्करेण विषपानं कृतं नीलकण्ठः जातः तथापि मृत्युञ्जयः। भगवतः शङ्करस्य नान्यथा विषं पीत्वा तु मृत्युः भवति एव, अमृतं पीत्वा अमरत्वं भवति, किन्तु अत्र विपरीतम्। अर्थात् भगवान् शङ्करः शङ्करः, भगवत्पादाः शङ्कराचार्याः, तद्वत् आचार्य शङ्करः शङ्करः, भगवान् शङ्करः शङ्करः, शं करोति इति शङ्करः। तर्हि मृत्युः वसुदेव कथयति, वसुदेवः मृत्युर्जन्मवतां वीर देहेन सह जायते, यदा अस्माकं जन्म भवति तस्मिन् समये मृत्योः अपि जन्म भवति, अर्थात् यस्य जन्म तस्य मृत्युः। प्रायः असुरैः तपः आचरितं, तपसः प्रयोजनं यदा यदा पृष्टं ब्रह्मणा तदा तदा असुराः उक्तवन्तः यद् अजरत्वम् अमरत्वम् इच्छामः। अजरत्वं नाम न जरावस्था भवतु, अमरत्वं नाम न मृत्युः भवतु। अजरत्वम् अमरत्वं ब्रह्मा कथयति इदं वरदानं तु मम पार्श्वे मम सविधे अपि नास्ति, तर्हि अहं कथं दातुं शक्नोमि, तत्र मम अधिकारः नास्ति, अन्यत् किमपि इच्छन्तु। पश्चादसुराः समये समये स्वबुद्ध्याः प्रयोगेण वरदानानि अभिलषन्ति, किन्तु भगवान् नारायणः भगवान् शङ्करः यथा कथमपि मार्गं निष्कास्य समाधानं यच्छन्ति। एवं च ते तौ कथयतः, तौ नाम हरिहरौ, एकः हरिः द्वितीयः हरः। यस्य कस्यापि देहस्य यथा कथमपि मृत्युः भवेत् तदर्थं विविधान् उपायान् ते कुर्वन्ति। भवतु कश्चित् तत्र भस्मासुरः भवति वा हिरण्यकशिपुः भवति, भगवान् हरिः स्तम्भात् अपि प्रकटितः भवति, एवं च यादृशः तादृशः दैत्यः भवति तस्य मृत्युः भवति। तर्हि अत्रापि षड् ऊर्मयः सन्ति, किन्तु एतासु षडूर्मिषु एकस्तु एका ऊर्मिः तादृशी वर्तते, अर्थात् मृत्युः। यदि मनुष्यः दृढसङ्कल्पयुक्तः अस्ति, शिवसङ्कल्पयुक्तः अस्ति, आत्मबलं वर्तते, मनोबलं वर्तते चेत् कदाचित् सः तृषायां बुभुक्षायां विजयं प्राप्तुं शक्नोति। यदि मनुष्यः दृढसङ्कल्पं शिवसङ्कल्पं करोति चेत् कदाचित् शोकग्रस्तः मोहग्रस्तः न भवति, किन्तु जरायाम् अस्माकं किमपि न चलति, मृत्यौ अस्माकं किमपि न चलति। तर्हि अत्र भगवत्पादाः कथयन्ति द्वौ धर्मौ शरीरस्य, द्वौ धर्मौ मनसः, द्वौ धर्मौ प्राणस्य। एवं प्रकारेण आहत्य षडूर्मयः भवन्ति। अत्र मनुष्यः इतस्ततः परिभ्रमति। किमर्थं भ्रमति? पातुं भोक्तुं वा। सर्वेषामपि अटनं भ्रमणं वर्तते। सूर्योदयात् सूर्यास्तं यावत् सर्वेपि परिभ्रमन्ति। किमर्थम्? उदरस्य पूर्तिः कर्तव्या वर्तते इति कृत्वा सर्वेपि व्यवसायं कुर्वन्ति, कर्म कुर्वन्ति। कारणम् उदरपूर्तिः। उदरं भरिणो जीवाः। श्रीमद्भागवत महापुराणस्य माहात्म्ये उक्तं वर्तते उदरं भरिणो जीवाः। जीवस्य मुख्यं कार्यं किं? वयं सर्वेपि जानीमः, प्रतिदिनं किञ्चिदेव भोक्तव्यमस्ति, किन्तु तत् उदरं पूरयितुम् आदिनम् अस्माकं पुरुषार्थः चलति। कर्म कुर्मः, कार्यं कुर्मः, व्यवसायं कुर्मः, उद्योगं कुर्मः। किमर्थम्? उदरपूर्त्यै। उदरं भरिणो जीवः। कदाचित् अस्माभिः विचार्यते यदि परमात्मना उदरं न दत्तं स्यात् चेत् बहु उत्तमं, किन्तु वयं जानीमः यदि एकवारं यदि कल्पनां कुर्मः यत् परमात्मना उदरं न दत्तं, पश्चात् विचारयतु कः मनुष्यः किं कर्तुं शक्नोति, किं करिष्यति? किमपि न करिष्यति। उदरं भरिणो जीवा इति उक्तं लिखितं, अतः
यद् उदरपूर्त्यै सर्वेषामपि उद्योगः चलति, उद्यमः भवति, व्यवसायः भवति। किमर्थम्? उदरपूर्त्यै। नान्यथा तत्र नास्ति क्षुधा, तत्र नास्ति तृषा चेत् कः मनुष्यः बहिर्गत्वा किमपि कार्ये प्रवृत्तः स्यात्? नैव स्यात्। प्रतिदिनम् अस्माभिः उदरपूर्तिः क्रियते, किन्तु प्रतिदिनं पुनः तद् उदरं रिक्तमपि भवति। उदरस्य अयं स्वभावः वर्तते। तर्हि अत्र एवं प्रकारेण मनुष्यः इतस्ततः परिभ्रमति। किमर्थं? तर्हि क्षुधां सन्तोषयितुं पानमिच्छति, भोजनमिच्छति। पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितं मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते। एतस्यां पृथिव्यां त्रीणि रत्नानि सन्ति। एकं जलम्, एकम् अन्नं, तृतीयं सुभाषितं, नाम अस्माभिः सुवचनानां यत् श्रवणं क्रियते, एतानि सर्वाण्यपि सुभाषितानि सन्ति। सुमधुराणि वचनानि सन्ति। सुमधुरं भाषितम् इति सुभाषितं, सुष्ठु भाषितम् इति सुभाषितं। तर्हि एवं प्रकारेण वयं एतस्य जगतः यात्रां कुर्मः। तर्हि मनुष्याः सर्वेपि इतस्ततः परिभ्रमन्ति, कदाचित् निमज्जन्ति, संसारसागरे निमज्जन्ति, अर्थात् पानमेव सर्वस्वं वर्तते, भोजनमेव सर्वस्वं वर्तते। एतादृश एव स्वभावः येषां वर्तते ते सर्वेपि संसारे वयं पश्यामः बहवः शोकग्रस्ताः, बहवः मोहग्रस्ताः। अत्रैव शोकः, अत्रैव मोहः इति पृथिव्यां सर्वेषां मानवानाम् अनुभवः। किन्तु मनसः स्वभावः अस्ति शोकमोहौ मनसः धर्मौ, तद्वत् अत्र उक्तम्। तर्हि एतेषु विजयः न प्राप्तव्यः, विवेकपूर्णः विचारः तत्र कर्तव्यः। जेतुं न शक्यते, अत्र विजयः न शक्यः। कश्चित् कथयति अहं राजा परीक्षितवत् भोजने विजयं प्राप्नोमि। प्राप्तुं शक्यते। कदा? एकादश्याम्, एकस्मिन् दिवसे। अद्य एकादशी अस्ति इति कृत्वा न जलं न अन्नम् इति विचिन्त्य कदाचित् तत्र विजयः एकदिनं यावत्। द्वितीयदिवसे प्रातः पुनः यथाशक्यं यथाशीघ्रं किमपि यच्छन्तु, समर्पयन्तु। गतदिनस्य व्रतमस्ति, बुभुक्षितः अस्मि, तृषार्तः अस्मि, किमपि दीयताम्, एतादृशः भावः भवति। शरीरम् इच्छति, किन्तु अस्माभिः विचार्यते जलं शरीरम् इच्छति, अन्नं शरीरम् इच्छति, किन्तु वस्तुतः प्राणस्य अयं धर्मः इति कृत्वा अस्माकं प्राणाः अभिलषन्ति यत् झटिति जलं, झटिति अन्नं प्राप्तव्यं वर्तते इति। प्राणस्य इमौ द्वौ धर्मौ, अस्माभिः क्षुधतृषौ देहस्य धर्मौ, शरीरस्य धर्मौ, तदपि वस्तुतः सत्यं, तत्रापि दोषः नास्ति। किन्तु अत्र भगवत्पादाः यत् कथयन्ति तत्र तु इदमेव कथनं वर्तते, शरीरस्य द्वौ धर्मौ, किन्तु जरा मृत्यु इति शरीरस्य धर्मौ, शोकमोहौ मनसः धर्मौ, एवं च क्षुधतृषौ वा क्षुधा तृषा, क्षुधतृषे इति प्राणस्य धर्मौ वा प्राणानां धर्मौ। तर्हि एतेषु षट्सु कस्यापि विजयः नास्ति, कदापि विजयः नास्ति। तर्हि एतेषां परिहारः कर्तव्यः, व्यतिरेकः कर्तव्यः, अत्र विचारः न कर्तव्यः। कारणम् एतेषु न केनापि विजयः सम्प्राप्तः, अतः विजयप्राप्तुं यत्नः न कर्तव्यः। सम्यक् प्रकारेण एतेषां षण्णाम् अपि परिचयं प्राप्य अग्रे ब्रह्मतत्त्वचिन्तनं कर्तुं काचित् यात्रा कर्तव्या इति भगवत्पादानां कथनं वर्तते। अग्रे पुनः एतस्यैव श्लोकस्य चर्चां वयं विधास्यामः। अद्य एतावदलम्। अद्यापि परमात्मनायम् अवसरः प्रदत्तः। एकादश्यां विशेषेण कर्तव्यं भोजनद्वयं, रात्रौ जागरणं प्रोक्तं, दिवसे हरिकीर्तनं। तर्हि प्रातःकाले पुनः विवेकचूडामणिरिति ग्रन्थस्य चिन्तनं कृतं। भगवच्चिन्तनमेवास्ति कारणं।
उत्तमाः सिद्धान्ताः अत्र भगवत्पादैः निरूपिताः सन्ति। पुनरेकवारम् इदं व्याख्यानं भगवच्चरणयोः समर्प्य भवतः सर्वान् प्रति कार्तज्ञभावं विनिवेद्य द्वाभ्यां श्लोकाभ्यां सत्रमिदमस्माभिः परिसमाप्यते। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ